दधिस्नानं समर्पयामि वयस्नानान्ते दधिस्नानं दधिक्राम्णो आकारे गन्धिष्णो तस्वस्य पाजिना सुरामीनो मुखाकारत्रण आयो मुखितारिकता महागणाधिपतये नमः दधिस्नानं समर्पयामि दधिस्नानान्ते शुद्धोदकेन स्नापयामि घृतस्नानं घृतं मिमिक्षे घृतमस्याजो निर्घृते श्वेतो घृतं वस्यधाम अनुक्वधमा वामादयत्वा घृतं वृषभभक्षिहव्यं घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धोदकेन स्नापयामि मधुपातारितायते मधुक्षरन्ति माध्वीर्नासन्तो गदे मधुनक्षमुखजो मधुमत्पार्थिवक्रोरज मधुद्यौरस्तु नः पिता मधुमान् वनस्पतिर्मधुमा अस्तु दूर्जः माध्वीर्गावो भवन्तु नः शुद्धोदकस्नानं समर्पयामि सरस्वती तु पञ्चदासो देशे भवत्सरिता पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि गङ्गिणः कुसहस्रयोजने वदन्वानि तन्वसि तीर्थोदकेन स्नापयामि अतमाभिषेकस्नानम्। ओ